श्रीहनुमत्स्तोत्रम्। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणा हनुमत्स्तोत्रमुत्तमम्। तप्तहाटकसङ्काशं नानापुष्पविराजितम् उदयत्पालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलम्। मौजिकौपिनकं हेम मययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कशैलेन्द्रधारिणम्। मूर्तित्रयात्मकं वीरं महाशौर्य महाहनुं हनुमन्तं वायुसूनं नमामि ब्रह्मचारिणम्। त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तं माञ्जनेयं नमाम्यहम्। पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवैस्तु राक्षसारिं नमाम्यहम्। अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणम्। सप्तवर्णमयं देवं हर्षं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम्। अष्टादशाधिपं देवं हेमवर्णमहातनुं नमामि जगतां वन्द्यं लङ्काप्रासाददाहनम्। अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम्। द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णत्सत्कायं भजे सुग्रीवमन्त्रिणम्। मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम्। त्रयोदशाक्षररहितं सीतादुःखनिवारणं सुरार्सुरगणैः सर्वैः संस्तुतं प्रणमाम्यहम्। हाहाकारमुखान्तनित्य दहनज्वालासमुज्ज्वलं विद्वन्मण्डलजातरोष परुषं श्रीरामदासं विभुम्। सञ्चूर्णीकृतधूम्रलोचन महाहय्याक्षिदरक्षोबलम् तं वन्दे रविधारणं सुरवरैर्यवन्द्यं समीरात्मजम्। रघुपतिपदभक्तं किङ्किणीकोत्तमाङ्गं मुकुलीलपरपद्मं मोद्यां तरङ्गे पुल
पुलकितविपुलाङ्गम् पुण्यलीलानुषङ्गम् वनचरकुलनाथं वायुपुत्रं नतोऽस्मि।